श्रीं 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 अङ्गं हरिपुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणीतानि गतागतानि मालादृशुर्मधुकरीव महोत्पलीया सा मे श्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानन्दक्षम् आनन्देहेतुरधिकं मुरवीदृशोऽपि ईशन्निषीदतु मयि क्षणभीक्षणार्थ मिन्दीवरोदरसरोहरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषपनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं पुत्ते भवन् मम भुजङ्गशङ्गनायः बाह्यन्तो मधुजितः श्रितकौस्तभीया हारावली हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमा वहतु मे कमलालयाः कालाम्बुदालीललितोरसे कैठघोरे धाराधरे स्फुरति या तडिदङ्गनेव मातु समस्तजगता महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनाया प्राप्तं पदं प्रथमता किल यत्प्रभावान् माङ्गल्यभाजिमधुमाधिनीं मन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्ध मन्दालसं च मकरालयकन्यकायाः दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन् किञ्चन विहद्र शिशो विषण्णे दुष्कर्मधर्ममापनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहा इष्टाविशिष्टमतयोऽपि ययादयाददुष्टा निविष्टपदं सुलभं लभन्ते दृष्टिप्रहष्टकम्